नमः राधा कृष्णाभ्यां नमः इंद्र अष्टदिक्पालकदेवतेभ्यो नमो नमः आदित्यादिनवग्रहदेवतेभ्यो नमो नमः ग्रामदेवतेभ्यो नमो नमः क्षेत्र अधिष्ठानदेवतेभ्यो नमो नमः कुलदेवतेभ्यो नमो नमः समस्त सद्गुरुदेवतेभ्यो नमो नमः श्री गुरुभ्यो नमः सर्वेभ्यो ब्राह्मण महाजनेभ्यो नमो नमः आदित्याय सोमाय मंगलाय बुधाय च गुरुशुक्रस्य राहवे केतवे नमः सप्तास्वरदारुणं प्रयन्तस्यमात्मनं श्वेतवदनं देवं तत्सूर्यं यं मुहूर्तम् ऋषे कूर्मो देवता सुदलं चन्दः आसाने विनियोगः ओम कूर्मासनाय नमः ओम अनन्तासनाय नमः उत्तिष्ठन्तु।